उत्साहं प्रयच्छति। यतोहि संवत्सरस्य आरम्भे जगद्गुरूणां श्रीचरणानां शुभाशीर्वादः अनुग्रहविशेषः अस्मिन् दिने प्रतिवर्षमपि अस्माभिः प्राप्यते। अतः तत्तादृशं दिनम् उद्घाटनदिने अस्मिन् इदानीं वयं बहु निरीक्षितक्षणं पश्यन्तः स्मः। सन्दर्भेऽस्मिन् उद्घाटनकार्यक्रमे वेदघोषं कर्तुम् आकारयामि चन्द्रशेखर हेब्बार प्रभृति छात्रगणम्। ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम वेदमनोच्चाचार्योऽन्ते वासिनमनुषास्ति। सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमदः। आचार्याय प्रियं धनमाहृत्य प्रजातन्तुं मा व्यवच्छेत्सीः। सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं भूत्यैन प्रमदितव्यं स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यं देवपितृकार्याभ्यान्न प्रमदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव। यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि। यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि नो इतराणि। एके चास्मच्छ्रेयागुंसो ब्राह्मणाः तेषां त्वयासनेन प्रश्वसितव्यं। श्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् ह्रिया देयम् भिया देयम् संविदा देयम्। अथ यदि ते कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् ये तत्र ब्राह्मणाः सम्मर्षिणः युक्ता अयुक्ताः अलोक्षा धर्मकामाः स्युः। यथा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः। अथाभ्याख्यातेषु ये तत्र ब्राह्मणाः सम्मर्षिणः युक्ता अयुक्ताः अलोक्षा धर्मकामाः स्युः। यथा ते तेषु वर्तेरन् तथा तेषु वर्तेथाः। एष आदेशः एष उपदेशः एषा वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्यम्। हरिः ओम्। वेदघोषम् उच्चारित वद्भ्यः चन्द्रशेखर प्रभृतिभ्यः छात्रेभ्यः साधुवादाः। इदानीं मङ्गलपद्यगानं कुरुतः आयुष्मन्तौ शशाङ्क श्रीवत्सौ परिसरीय छात्रौ। श्री शारदाम्बां भजे श्रितकल्पवल्लीं कारुण्यवारां निधिं
कलिकल्मषग्निं श्रीशारदाम्बां भजे श्रितकल्पवल्लीं कारुण्यवारां निधिं कलिकल्मषग्निं श्रीशारदाम्बां भजे श्रितकल्पवल्लीम्। इन्द्रादिदेवार्च पादाम्बुजाताम् ईशित्वमुख्याष्टसिद्धिप्रदात्रीम् इन्द्रादिदेवार्च पादाम्बुजाताम् ईशित्वमुख्याष्टसिद्धिप्रदात्रीम् ऊहापथातीतमाहात्म्ययुक्तां मोहान्धकारापह स्वाभिधानाम् ऊहापथातीतमाहात्म्ययुक्तां मोहान्धकारापह स्वाभिधानाम् मोहान्धकारापह स्वाभिधानाम् श्रीशारदाम्बां भजे श्रितकल्पवल्लीं कारुण्यवारां निधिं कलिकल्मषग्निं श्रीशारदाम्बां भजे श्रितकल्पवल्लीम्। श्रीशङ्कराचार्य संसेविताङ्घ्रिं श्रीशृङ्गगिर्याख्यपुर्यां वसन्तीं श्रीशङ्कराचार्य संसेविताङ्घ्रिं श्रीशृङ्गगिर्याख्यपुर्यां वसन्तीं श्रीवाग्विभूत्यादिदानप्रवीणां श्रीवाग्विभूत्यादिदानप्रवीणां श्रीभारतीतीर्थहृत्पद्मवासां श्रीवाग्विभूत्यादिदानप्रवीणां श्रीभारतीतीर्थहृत्पद्मवासां श्रीभारतीतीर्थहृत्पद्मवासां श्रीशारदाम्बां भजे श्रितकल्पवल्लीं कारुण्यवारां निधिं कलिकल्मषग्निं श्रीशारदाम्बां भजे श्रितकल्पवल्लीं कारुण्यवारां निधिं कलिकल्मषग्निं श्रीशारदाम्बां भजे श्रितकल्पवल्लीम्। मङ्गलपद्यगानं कृतवतोः शशाङ्कश्रीवत्सयोः कृते साधुवादाः वितीर्यन्ते। इदानीं समागतान् सर्वान् अपि स्वागतीकर्तुम् अस्माकं परिसरस्य निदेशकवर्यान् आचार्यान् हंसधर झा वर्यान् अत्र अनुरुन्धे। ॐ यं शैवासमुपासते शिवेते ब्रह्मेति वेदान्तिनो बौद्धा बोधेते प्रमाणपटवः कर्तेति नैयायिका अर्हन्नित्यथ जैनशासनरता कर्मेति मीमांसका सोऽयं वो विदधातु वाञ्छितफलं त्रैलोक्यनाथो हरिः
शारदा शारदां भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। अज्ञानां जाह्नवीतीर्थं विद्यातीर्थं विवेकिनां सर्वेषां सुखदं तीर्थं भारतीतीर्थमाश्रये। विद्याविनयसम्पन्नं वीतरागं विवेकिनं वन्दे वेदान्ततत्त्वज्ञं विधुशेखरभारतीम्। अनन्तानन्त पदविभूषितानां श्री दक्षिणाम्नाय श्रृंगेरी शारदा पीठाधीश्वराणां जगद्गुरु श्री श्री भारती तीर्थ महास्वामिनां करकमल संजाताः जगद्गुरु श्री श्री विधुशेखर भारती स्वामी चरणाः। तथैव अस्माकं सौभाग्यात् पूज्याः समुपस्थिताः तिरुपतितः समागताः कुप्प सुब्रह्मण्य अवधानीवर्याः। अस्माकं परिसरस्य स्थानीय प्रबंध समितेः अध्यक्षाः गुरुसेवा निरताः श्री दक्षिणाम्नाय श्रृंगेरी शारदा पीठस्य प्रशासकाः श्रीमन्तः मुरली पीए महाशयाः। गुरुसेवापरायणाः श्रीमठीयाः विद्वांसः ब्रह्मचारिणः कर्मचारिणः पुण्यशालिनः अनुचराश्च। राष्ट्रीय संस्कृत संस्थानस्य कुलपतिचराः अस्माकं अभिभावकाः सारस्वतपुरुषाः आचार्यप्रवराः एपी सच्चिदानंद उडुपवर्याः। अस्माकं स्नेहपाशबद्धाः अस्माकं मार्गदर्शकाः आचार्याः CSSN नरसिंहमूर्तिमहोदयाः। अस्मत्परिसरीयाः सम्मान्याः विद्वांसः विदुष्यः प्रेयांसः छात्राः छात्र्याः आत्मीयाः कर्मचारिणः मीडिया बान्धवाः अन्ये सभ्याः श्रोतारश्च। जानीमो वयं यत् सतां सद्भिः संगः कथमपि हि पूर्णेन भवति। वस्तुतः नूनमेव अस्माकं पूर्णफलमेव यत् अद्य साक्षात् शिवस्वरूपाणां जगद्गुरु शंकराचार्याणां दिव्यसन्निधौ सप्ताहव्यापी संस्कृतोत्सवस्य शुभारंभार्थं वयं समवेताः स्मः। तत्रापि इदानीं स्वयमेव श्रीचरणाः संस्कृतोत्सवस्य उद्घाटनं विधाय अस्मान् अनुग्रहीष्यन्ति इत्यस्माकं परमं सौभाग्यम्। नैतावदेव अवसरेऽस्मिन् जगद्गुरु श्रीचरणाः अस्माकं परिसरस्य वाक्यार्थ भारती नामिकायाः शोधपत्रिकायाः तथा च भारती नामिकायाः वार्षिकपत्रिकायाः द्वयोरपि निजपावन कमलाभ्यां विमोचनमपि करिष्यन्ति। अन्ते च करुणामूर्तयः जगद्गुरवः स्वीयैः दिव्यैः आशीर्वचोभिः अस्मान् सनाथयिष्यन्ति इत्यपि अस्माकं नितान्तं भागधेयम्। एवं हि श्रीचरणानाम् अनुग्रहस्य विषये किं वा वक्तुं शक्यते। विश्वस्मिन् विश्वे विस्तृतस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य द्वादशसु परिसरेषु विद्यावैभव सम्बलितस्य अस्य राजीव गांधी परिसरस्य अस्ति काचित् विशिष्टैव ख्यातिः इत्यत्र विद्याधिष्ठात्र्याः श्री शारदाम्बायाः तथा च श्री दक्षिणाम्नाय श्री शारदा पीठाधीश्वराणाम् उभयेषां जगद्गुरूणाम् आशीर्वादः एतद्द्वयमपि विद्यते परमं कारणम् इत्यत्र न सन्देहः। उक्तमपि कीटोपि सुमनः संगात् आरोहति सतां शिरः। वस्तुतः अत्र नास्ति अतिशयोक्तिः। यतः परिसरोऽयं नास्ति तथा भूते सर्वसौविध्य युक्ते नगरे अवस्थितः, अपितु सामान्य ग्रामे
पर्वत वनावृते क्षेत्रे अवस्थितोऽस्ति, किन्तु अत्रत्येषु छात्रेषु काचित् विलक्षणैव दृश्यते प्रतिभा। अत्रत्याः छात्राः तद्विलक्षणप्रतिभाबलेनैव प्रायः विजित्यैव आगच्छन्ति बहुविधसंस्थाभ्यः प्रत्यब्दं पुरस्कारान् पदकानि च। अतः स्पष्टं यदत्र भगवत्याः शारदाम्बायाः तथा श्री श्री जगद्गुरुचरणानाम् अस्ति काचित् अहैतुकी कृपा। इदमेव कारणं यत् अत्रत्येषु गुरुवृन्देषु तेषां शिष्येषु च काचित् पृथगेव अनुभूयते उत्साहः आत्मविश्वासश्च। यथा हरिभक्तः दृढविश्वासेन कथयति, का चिंता मम जीवने यदि हरिः विश्वम्भरो गीयते, तद्वदेव अस्माकं शृङ्गगिरिपरिसरीयाणां समेषां हृदि दृढः प्रत्ययः अस्ति यत् का चिन्तास्मद् जीवने यदि गुरुः साक्षात् शिवः सेव्यते। का चिन्तास्मद् जीवने यदि गुरुः साक्षात् शिवः सेव्यते। एवं हि अवसरेऽस्मिन् पूज्याः श्री श्री जगद्गुरवः ये खलु आध्यात्मकार्येषु सततं निमग्नाः भवन्ति एव पुनश्च भक्तानामपि उपकाराय प्रत्यहं काले काले आशीर्वादार्थमपि समयं कल्पयन्ति। एवं बहु व्यस्ताः सन्तोपि जगद्गुरवः श्रीचरणाः अस्माकं प्रार्थनाम् अङ्गीकृत्य अस्मान् अनुगृह्णन्ति इति हेतोः अहं श्रीचरणेषु साष्टांग परिसरपक्षतः साष्टांगं प्रणम्य स्वागतं सुस्वागतं व्याहरामि। एवं ही स्वागतं ज्ञापयामि अस्माकं शुभचिन्तकानां श्री दक्षिणाम्नाय श्रृंगेरी शारदा पीठस्य अत्यन्तं प्रशासक महोदयानां गुरुसेवा निरतानां श्रीमतां मुरली पीए महाशयानामपि ये खलु अत्यन्तं सौहार्दभावेन पश्यन्ति अस्मत् संस्थां श्री राजीव गांधी परिसरम्। क्रमेऽस्मिन् ज्ञातव्यमस्ति यत् अस्माकं परिसरीय मेधावी छात्राणां कृते श्री शारदा पीठ पक्षतः दीयमान स्वर्ण पदक व्यवस्थायां तथा च छात्रावासीय छात्राणां कृते भोजनान्न प्रदाने श्रद्धेयानां प्रशासक महोदयानां साहाय्यं नितरां स्तुत्यमस्ति। एवमेव साभिवादनं स्वागतं व्याहरामि सारस्वत पुरुषाणां आचार्य एपी सच्चिदानन्दमूर्तिवर्याणां येषां सदैव मार्गदर्शनं प्राप्यते अस्माभिः। क्रमेऽस्मिन् स्वागतं व्याहरामि श्रद्धेयानां ये खलु तिरुपतितः समागताः सन्ति अस्माकं मध्ये अस्माकं सौभाग्यात् आचार्याः कुप्प शिवसुब्रह्मण्य अवधानी वर्याः तेषाम् अपि परिसरपक्षतः हृदयेन सप्रणामं स्वागतं सुस्वागतं व्याहरामि। तद्वदेव स्वागतं वच्मि आचार्य नरसिंहमूर्ति महोदयानामपि येषां कर्तव्यनिष्ठां वयं सदैव स्मरामः। एवमेव सश्रद्धं स्वागतं करोमि गुरुसेवा पारायणानां श्रीमठीय विदुषां ब्रह्मचारिणां अत्रत्य कर्मचारिणां अनुचराणां च येषाम् उपस्थित्या अस्माकं कार्यक्रमस्य शोभायां वृद्धिर्जाता अस्ति। एवं ही अवसरेऽस्मिन् स्वागतं करोमि अस्मत्परिसरीयाणां विदुषीणां कर्मचारिणां च येषां सहयोगेन कार्यक्रमोऽयं सफलः जायमानोऽस्ति। अथ च साशीर्वादं वितनोमि साधुवादान् अस्माकं प्रियछात्राणां छात्रीणां च कृते येषां विना कार्यक्रमस्यास्य कल्पना एव न कर्तुं शक्यते।
पुनश्चास्माकं कार्यक्रमस्य साफल्ये ये केचन सन्ति प्रत्यक्ष परोक्ष सहायकाः मीडिया बान्धवाः समुपस्थिताः सभ्याः नागरिकाः तेषां समेषां परिसरपक्षतः एकतन्त्रेण स्वागतं व्याहृत्य विरमामि विस्तरात्। जयतु संस्कृतं, जयतु भारतं, जयतु श्री शारदापीठम्। अस्माकं परिसरस्य निदेशकवर्येभ्यः आचार्येभ्यः हंसधर झावर्येभ्यः अपि सन्दर्भेऽस्मिन् स्वागतं व्याहरामि। तथैव मुख्यालयस्य अधिकारिणः अपि सन्दर्भेऽस्मिन् स्मरामि। कुलपति प्रभृति सर्वेपि अधिकारिणः अस्माकम् अत्र कार्यक्रमसञ्चालने सहयोगं कुर्वन्तः वर्तन्ते। अतः तेभ्यः अपि सन्दर्भेऽस्मिन् स्वागतं व्याहृत्य आचार्येभ्यः हंसधर झावर्येभ्यः प्रणामं विनिवेद्य अग्रे सरामि। अस्माकं परिसरे बहूनि पुस्तकानि बहवः ग्रन्थाः प्रकाश्यन्ते। तदा तदा अध्यापकाः अपि ग्रन्थस्य प्रकाशनं कुर्वन्ति। परम्परारूपेण अस्माकं परिसरे वाक्यार्थभारती इति कश्चन ग्रन्थविशेषः यस्मिन् विदुषां लेखाः विराजन्ते तत्तादृशग्रन्थविशेषः प्रतिवर्षमपि अत्र जगद्गुरूणां करकमलाभ्याम् आविष्क्रियते। अतः सन्दर्भेऽस्मिन् जगद्गुरूणां चरणारविन्दयोः प्रार्थनां समर्पयामि यत् वाक्यार्थभारती नामकं ग्रन्थरत्नम् आविष्कुर्वन्तु इति। तदर्थं ग्रन्थसम्पादकान् आचार्यान् वेङ्कटेशताताचार्यवर्यान् अत्र ग्रन्थसमर्पणार्थम् आकारयामि। तथैव निदेशकवर्याः अपि तैः सह भवन्तु इति। अस्य ग्रन्थस्य आविष्करणे महान्तं प्रयासं कृतवन्तः अस्माकं सङ्गणकतज्ञाः रवीशभट्टवर्याः। अतः तानपि अत्र आकारयामि। आगत्य श्रीचरणानाम् आशीर्वादं स्वीकुर्वन्तु। तथैव पूर्वं शारदा इति पत्रिका भवति स्म। वाक्यार्थभारती शारदा इति द्वौ ग्रन्थौ प्रकाश्येते। परन्तु अस्मिन् वर्षे किञ्चित् परिवर्तनं सम्पादितम् अस्ति। वाक्यार्थभारती ग्रन्थः विशिष्टग्रन्थः विश्वविद्यालय अनुदान आयोगेन सम्मानितः ग्रन्थः सञ्जातः। अतः सः ग्रन्थः विशिष्टः जातः।
शारदा पत्रिका अथवा शारदा नामकः अस्माकं परिसरे प्रकाश्यमानः ग्रन्थः विश्वविद्यालयस्य विशिष्टः ग्रन्थविशेषः जातः अस्ति। अतः छात्राणां लेखप्रकाशनार्थं कश्चन प्रकल्पः अपेक्षते इति अस्माकम् आचार्याणां नवीनवळ्ळवर्याणां चिन्तनम् आसीत्। तच्चिन्तनानुसारम् अस्मिन् वर्षे इदं प्रथमतया भारती नामिका पत्रिका प्रकाश्यते। अतः सन्दर्भेऽस्मिन् जगद्गुरून् सम्प्रार्थये भारती नामिकां पत्रिकाम् आविष्कुर्वन्तु इति। तदर्थं तत्र आचार्यान् कृष्णानन्तपद्मनाभवर्यान् तथैव आचार्यान् नवीनहोळ्ळवर्यान् अत्र आकारयामि। तैः सह ये अन्ये कार्यं कृतवन्तः तेपि आगत्य ग्रन्थाविष्करणं सम्पादयन्तु, ग्रन्थं समर्पयन्तु इति च। आचार्येभ्यः धन्यवादाः, नवीनहोळ्ळ प्रभृतिभ्यः आचार्येभ्यः। इदानीं धन्यताविष्कृतिसन्दर्भः अस्ति। समागतेभ्यः सर्वेभ्यः कार्तज्ञं विनिवेदयन्ति अस्माकं संस्कृतोत्सवसमितिसदस्याः आचार्याः नवीनहोळ्ळवर्याः। तान् अहम् अत्र आकारयामि। धन्यवाद आविष्करणं कुर्वन्तु इति। शिष्यहृत्पद्मसूर्याय सत्याय ज्ञानरूपिणे वेदान्तवाक्यवेद्याय शिवाय गुरवे नमः। गुरुरादिरनादिश्च गुरुः परमदैवतम्। अस्माकं मानवानां जीवनयात्रायाः आरम्भः भवति यदा गुरुप्राप्तिर्भवति। यावत्पर्यन्तं गुरुः न लभ्यते तावत्पर्यन्तम् अस्माकं जीवनयात्रा लक्ष्यम् उद्दिश्य न प्रवर्तते। गुरुरिति तत्त्वमुच्यते न तु व्यक्तिः। गुरुतत्त्वस्य प्राप्तिः सरलैव, गुरुप्राप्तिः सरलैव सुलभैव, परन्तु शिष्यः दुर्लभः, शिष्यत्वं दुर्लभम्। शिष्यस्य लक्षणानि बहूनि उक्तानि सन्ति। ऋजवो मृदवः स्वच्छाः विनीता ब्रह्मचारिणः।
एवं कृतसमीपास्ते वाङ्मनः कायकर्मभिः शोध्या बोध्या यथा न्यायम् इति शास्त्रेषु निर्णयः। यावत्पर्यन्तं शिष्याणां योग्यता नास्ति तावत्पर्यन्तं सः गुरुतत्त्वम् अभिज्ञातुं न शक्नोति, गुरुतत्त्वात् लाभं प्राप्तुं न शक्नोति, ज्ञानं प्राप्तुं न शक्नोति। अतः अस्माभिः आदौ शिष्यत्वं सम्पादनीयं, शिष्यस्य या योग्यता सा योग्यता सम्पादनीया। ऋजवो मृदवः स्वच्छाः विनीता ब्रह्मचारिणः इति लक्षणम् उक्तम्। ऋजुत्वं भवेत्, मृदुत्वं भवेत्, स्वच्छत्वं भवेत्, विनीतत्वं भवेत्, विनम्रता भवेत्। तत्र ईश्वरस्य लक्षणं कथ्यते दैन्यप्रियत्वाच्च ईश्वरस्य इति। दैन्यं प्रियं यस्य सः दैन्यप्रियः। ईश्वरस्य दैन्यं प्रियं भवति इति न तु दार्ष्ट्यं। तथैव ईश्वरस्वरूपी वर्तते गुरुः, तस्यापि गुरोः दैन्यप्रियत्वं शिष्याणां दैन्यं प्रियं भवति, न तु दार्ष्ट्यम्। अत एव उच्यते ऋजवो मृदवः स्वच्छाः विनीता ब्रह्मचारिणः। एतादृशं लक्षणं यदि अस्माकमस्ति, योग्यता यदि अस्ति, अवश्यमेव गुरुप्राप्तिर्भवति। गुरुरिति तत्त्वमुच्यते। गुरुतत्त्वस्य अभिज्ञाने सामर्थ्यं योग्यता अस्माकं भवति, अन्यथा तु न भवति। एतादृशाः शिष्याः यदा गुरुं प्राप्नुवन्ति तदानीं सः गुरुः किं करिष्यति? वाङ्मनः कायकर्मभिः यदा कृतसमीपाः भवन्ति, अत्र रमणीयम् उदाहरणमपि कथयन्ति। वाङ्मनः कायकर्मभिः यदा कृतसमीपाः भवन्ति शिष्याः, तदानीं शोध्या बोध्या यथा न्यायम्। यथा कश्चन दीपः समीपस्थं जनं प्रकाशयति, दूरस्थमपि जनं प्रकाशयति, अतिदूरस्थं जनं नैव प्रकाशयति। तस्मात् अस्माभिरपि गुरुसान्निध्यं प्राप्तव्यं। वाङ्मनः कायकर्मभिः कृतसमीपाः यदि भवन्ति, वाचा मनसा कायेन कर्मणापि यदि गुरुसामीप्यं यदि अस्माकमस्ति, तर्हि गुरुः अस्मान् अनुगृह्णाति। कीदृशः अनुग्रहः भविष्यति? शोध्या बोध्या यथा न्यायं। शोधयति गुरुः अस्मान्, अनन्तरं बोधयति। यतो हि कण्टकयुक्ते क्षेत्रे बीजावापः केनापि विवेकिना न क्रियते। तस्मादादौ निष्कण्टकीकरणं प्राथम्यं भजते। ततः परं तत्र बीजावापः उपदेशः, विद्योपदेशः क्रियते। अत एव तत्र बहुविध प्रायश्चित्तमपि विददाति। प्रायश्चित्तं गुरुर्दद्यात् इति। अस्य सर्वस्यापि प्राप्त्यर्थं बहुविधलक्षणानां बहुविधलक्षणलक्षितत्वस्य सम्पादनाय, योग्यतायाः सम्पादनाय शिष्याणां तत्र महान् प्रयासः, कठोरपरिश्रमः आवश्यकः। अन्यथा अस्माकं गुरुप्राप्तिर्न भवति, गुरुव्यक्तिप्राप्तिर्भवति, गुरुतत्त्वस्य प्राप्तिर्न भवति। गुरुतत्त्वात् यत् प्राप्तव्यं तत् न लभ्यते। तस्मात् अस्माभिः छात्रैः सर्वैः अपि, न केवलं छात्रैः, ये श्रेयस्कामाः सन्ति तैः सर्वैरपि मानवैः गुरुः अवश्यं प्राप्तव्यः, गुरोः अनुग्रहः प्राप्तव्यः। अस्माकं तु प्रतिवर्षम् एषः अवसरः कश्चन लभ्यते। सम्प्रति स च अवसरः अस्य वर्षस्य प्राप्तः वर्तते। अतः अस्माभिः अत्यन्तं परिपूर्ण सम्पूर्ण समर्पणभावेन गुरुतत्त्वस्य स्वीकरणाय बद्धश्रद्धैः भवितव्यमस्ति। अस्मिन् अवसरे अस्माकं परिसरीयपत्रिकायाः विमोचनं कृत्वा अस्य संस्कृतोत्सवस्य उद्घाटनं च विधाय अस्मान् अनुगृहीतवन्तः सन्ति परमपूज्याः जगद्गुरुचरणाः। अतः तेभ्यः तेषां चरणकमलयोः प्रणाममात्रं समर्पयामि। एवमत्र तिरुपतितः वेदब्रह्मश्री शिवसुब्रह्मण्य अवधानिनः समागताः सन्ति। तेभ्यः अपि अस्मिन् अवसरे हार्दं कार्तज्ञं विनिवेदयामि। एवम् अस्माकं श्रीमठस्य प्रशासकाः,
श्रीमन्तः मुरळीवर्याः अपि अत्र बहुधा अस्मान् उपकुर्वन्ति, तेभ्यः अपि हार्दं कार्तज्ञं निवेदयामि। एवम् अत्र आगताः सन्ति अस्माकं विश्वविद्यालयस्य कुलपतिचराः आचार्याः ए.पी. सच्चिदानन्दवर्याः, एवमेव अस्माकं परिसरस्य निदेशकचराः सन्ति आचार्याः नरसिंहमूर्तिवर्याः, एवमेव अन्ये अत्र ये सभ्याः बाह्याः आगताः सन्ति, मठीयाः ये आगताः सन्ति, एवम् अत्र ये गुरुभवने विद्यमानाः सन्ति, गुरुचरणानां सन्निधौ विराजमानाः ये सन्ति, तेभ्यः सर्वेभ्योऽपि हार्दं कार्तज्ञं निवेदयामि। अस्य कार्यक्रमस्य साफल्याय कृतश्रमाः ये सन्ति अस्माकं समितिसदस्याः, ये च अन्ये प्राध्यापकाः सन्ति, ये च छात्राः सन्ति, तेभ्यः सर्वेभ्योऽपि कार्तज्ञं विनिवेद्य विस्तरात् विरमामि। आचार्येभ्यः नवीनवल्लवर्येभ्यः अपि सन्दर्भेऽस्मिन् कार्तज्ञकुसुमानि समर्पयामि। बहु निरीक्षितः समागतः इदानीं प्रतिवर्षमपि अस्माकं परिसरस्य सदस्यानां मनांसि एतद्दिनार्थं त्वरमाणानि भवन्ति, अतः सः सन्दर्भः अत्र आगतः अस्ति। अतः सम्प्रार्थये परमपूज्यानां जगद्गुरूणां श्री श्री विधुशेखर भारती महास्वामिनां चरणारविन्दयोः यत् आशीर्वाद प्रदानेन अस्मान् सर्वानपि उद्धरन्तु अनुगृह्णन्तु इति। माला सुधा कुंभ विबोध मुद्रा विद्या विराजत्करवारिजाताम् अपार कारुण्य सुधाम्बुराशिं श्री शारदाम्बां प्रणतोऽस्मि नित्यं। स्तुवन् मोहतमस्तोम भानुभावमुपेयुषः स्तुमस्तान् भगवत्पादान् भवरोगभिषग्वरान्। अस्मिन् वर्षे संस्कृत महोत्सवः अधुना समारब्धः। 7 दिनपर्यन्तं विशेषतः विविधानां स्पर्धादीनाम् आयोजनपूर्वकं संस्कृत अनुरागिणां संस्कृतभाषाम् अध्येतुम् इच्छतां जनानां प्रोत्साहनार्थं विविधानां स्पर्धादीनाम् आयोजनपूर्वकं विशेषतः समाचर्यमाणः अस्ति अयं महोत्सवः इति महतः प्रमोदस्य स्थानमिदं। संस्कृतभाषा इयं प्राचीना सर्वासां भाषाणां जननी इति तु सर्वे जानन्त्येव। इयं भाषा अस्माकं जीवनसार्थक्यार्थम् अवश्यम् अपेक्षिता वर्तते। अस्यां भाषायां ये उपदेशाः उपनिबद्धाः सन्ति ते सर्वेपि मनुष्याणां श्रेयोर्थम् अत्यन्तम् अपेक्षिताः सन्ति। न केवलम् एतद्राज्ये वा एतद्देशे वा विद्यमानानां जनानां, किन्तु कृत्स्नेऽस्मिन् जगतीतले यत्र कुत्रापि यः जनः अस्ति सः
यदि श्रेयः प्राप्तुमिच्छति श्रेयः प्राप्त्यर्थं मम अस्य मनुष्यजन्मनः सार्थक्यार्थं किं कर्तव्यम् इति यदा सः चिन्तयितुम् आरभते तदानीं तदीयचिन्तायाः तदीयजिज्ञासायाश्च पूरणम् अत्र भवति। अस्यां भाषायाम् उपनिबद्धैः उपदेशैः भवति। तादृशाः उपदेशाः अस्यां भाषायाम् उपनिबद्धाः सन्ति। यतोहि तत्र न केवलं जीवनमात्रं कर्तुं प्रयतितव्यम् अस्माभिः, किन्तु अस्य जीवनस्य सार्थक्यं सम्पादयितुमपि अवश्यं प्रयतनीयं भवति मनुष्येण। यतोहि जीवनार्थं प्रयत्नस्तु मनुष्यैरपि क्रियते, प्राणिभिरपि क्रियते। तत्र जीवनार्थं प्रयत्नः इति तु उत्पन्नमात्रस्य अवश्यं भवत्येव। यो यः उत्पन्नः मनुष्यो वा भवतु तिर्यञ्चो वा भवन्तु, उत्पन्नाश्चेत् आमरणं जीवनार्थं प्रयत्नः कर्तव्य एव। तत्र उपायास्तु विलक्षणाः भवन्ति। मनुष्यस्य जीवनार्थं विलक्षणाः उपायाः सन्ति, तिरश्चां जीवनार्थं तु उपायाः विलक्षणाः सन्ति इत्येव अस्ति। इति वैलक्षण्यं किञ्चित् स्यात्, परन्तु जीवनार्थं प्रयत्नः तत्तदुपायैः योग्यैरुपायैः प्रयत्नः इति तु सर्वैरपि क्रियते एव। उत्पन्नैः सर्वैरपि तत्तत् कर्मानुरोधेन यादृशं शरीरं प्राप्तवन्तः जीवाः सन्ति, तच्छरीरे जीवनकाले जीवनार्थं प्रयत्नं तु सर्वेपि कुर्वन्त एव सन्ति, सर्वेपि जीवाः कुर्वन्त एव सन्ति। तथापि मनुष्यस्य किम् असाधारण्यं, मनुष्येण किं कर्तव्यम्, असाधारणतया मनुष्येण किं कर्तव्यम् इत्युक्ते, यथा जीवनार्थं प्रयत्नः क्रियते स तु कर्तव्य एव भवति, अनिवार्यः। एवमेव जीवनस्य साफल्यार्थमपि विशेषतः प्रयत्नः मनुष्यैः कर्तव्यः। अन्यथा तिरश्चां मनुष्याणाञ्च किमपि वैलक्षण्यं न स्यात्। अतः विशेषतः जीवनस्य साफल्यार्थं विशेषतः प्रयत्नः कर्तव्यः। परन्तु कथं कर्तव्यः प्रयत्नः, जीवनस्य सार्थक्यं सम्पादयितुं किं कर्तव्यम् अस्माभिः इति चेत् तदर्थम् उपदेशः शास्त्रेषु क्रियते। संस्कृतभाषायाम् उपनिबद्धेषु वेदेषु तदनुसारि शास्त्रादिषु च अयं विषयः, एतदर्थम् उपदेशश्च अस्माभिः लब्धुं शक्यते। अतः कृत्स्नेऽस्मिन् जगतीतले यः कोऽपि मनुष्यः मदीयस्य अस्य जीवनस्य सार्थक्यार्थं किं कर्तव्यम् इति यदा चिन्तयति तदानीं तस्य समीचीनः उपदेशः अस्मदीयेषु ग्रन्थेष्वेव लभ्यते इत्यत्र न कोऽपि सन्देहः। अतः एतादृशं वैशिष्ट्यं संस्कृतभाषायाम् उपनिबद्धेषु ग्रन्थेषु च वर्तते। तादृशसंस्कृतभाषायाः अध्ययनावसरः तस्यां भाषायाम् उपनिबद्धानां ग्रन्थानाम् अध्ययन अवसरश्च भवद्भिः सर्वैरपि प्राप्तः इति महतः प्रमोदस्य स्थानम्। अतः इदं सम्यक् विज्ञाय अस्याः भाषायाः अस्याः विद्यायाश्च अस्य वाङ्मयस्य माहात्म्यं सम्यक् ज्ञात्वा विशेषतः अस्य अध्ययने अवधानं दातव्यं। भाषायाः अध्ययने ग्रन्थानाम् अध्ययने च विशेषतः अवधानं दातव्यं। तेन अस्माकमपि जीवनस्य सार्थक्यं भवति। एवम् अस्माभिर्ज्ञाताः ये विषयाः तेषाम् उपदेशः अन्येभ्यः यदि क्रियते तर्हि अन्येषामपि मार्गदर्शनं लब्धं भवति। तेपि सार्थक्यं भजेरन्। अतः
जीवनस्य सार्थक्यं कृत्स्नस्यापि जगतः श्रेयः अस्यां भाषायां निहितं वर्तते। अतः सावधानम् अस्याः भाषायाः अध्ययनं कर्तव्यम्। अस्याः प्रचारविषये विशेषतः प्रयत्नः आस्थेयः इति अस्मिन् सन्दर्भे वयं वक्तुमिच्छामः। तत्र बहवः उपदेशाः सन्ति। वेदेषु, शास्त्रेषु, पुराणेषु, इतिहासादिषु, काव्येषु बहवः बहुविधाश्च उपदेशाः तत्र सन्ति। यथा तत्र गीतायां भगवान् बहुत्र बहूनां पदार्थानां विषये सात्विक राजस तामसभेदेन उपदेशं करोति भगवान्। यथा दानं सात्विकं राजसं तामसम् इति त्रिविधं, यज्ञः त्रिविधः, तपः इत्येवं रीत्या एवं बुद्धिः तत्र ज्ञानं बुद्धिः इत्यादिकं सर्वमपि सात्विकराजसतामसभेदेन त्रिधा भगवान् दर्शयति। तत्र कर्ता कर्तुः विषये भगवता एवं रीत्या विभागः कृतः अस्ति। यथा मुक्तसङ्गः अनहंवादी धृत्युत्साहसमन्वितः सिद्ध्यसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते। बहूनि कार्याणि क्रियन्ते अस्माभिः, बहुभिः बहूनि कार्याणि क्रियन्ते। सर्वेपि जनाः अस्मिन् प्रपञ्चे सर्वेपि जनाः यस्मिन् कस्मिंश्चित् कार्ये व्यापृताः भवन्त्येव। परन्तु तत् कार्यं कथं कर्तव्यं, तत् कर्तृत्वं यत् आत्मन्यस्ति तादृशकर्तृत्वं कीदृशं भवेत् इति भगवान् एतेषु श्लोकेषु उपदिशति। कीदृशो भवेत्, कीदृशो मा भूत् इति द्वयमपि भगवान् अस्मिन् श्लोके उपदिशति। यथा एतेषु श्लोकेषु उपदिशति भगवान्। यथा मुक्तसङ्गः इत्युक्ते फलाभिसन्धिरहितः। फले सङ्गः मा भूत्, कार्ये सङ्गः भवेत्। यत् कार्यं कर्तुं प्रयतमानाः स्मः तस्मिन् कार्ये अस्माकं श्रद्धा भवेत्, तस्मिन् कार्ये अस्माकं सङ्गः भवेत्, न तु फले। फलं तु स्वयं भवत्येव। कार्यं यदि सम्यक् प्रवर्तते तर्हि फलम् अवश्यं भवत्येव। फलस्य चिन्ता नैव अस्माभिः कर्तव्या। कार्यं सम्यक् क्रियते वा न वा, तस्य वैगुण्यादिकं यथा न भवेत् तथा अस्माभिः कार्यं साङ्गं कार्यम् अस्माभिः कर्तव्यं। तदानीं फलं स्वयमेव उपनतं भवति। अतः मुक्तसङ्गः अनहंवादी, अहमेव सर्वं करोमि इति भावना मा भूत्। मनसि एतादृशः भावः मा भूत्। अहमेव सर्वं करोमि, मां विना अन्यः कोऽपि इदं कर्तुं न शक्नोति इति ईदृशः भावः मनसि न भवेत् इति भगवान् वदति। इदमत्यन्तम् आवश्यकम्। एतादृशः भावः यदि मनसि भवति, अहमेव सर्वं करोमि, मां विना किमपि न प्रचलति इति एतादृशः भावः यदि भवति, तदानीं यदा कदाचित् अनेन कार्येषु भङ्गः अनुभोक्तव्य एव भवति। यदा कदाचित् यदि ये तथा कुर्वन्ति तेषाम् अनुभवारूढः अयं विषयः। अतः एतादृश अहङ्कारो मा भूत्। एतत् कार्यं कर्तुं मया अवसरो लब्धः, भगवता अवसरः प्रदत्तः, अतः भगवत्कृपया ज्येष्ठानां मार्गदर्शनेन अभियुक्तानां मार्गदर्शनेन च इदं कार्यं कुर्वन् अस्मि इति एतादृशः भावः भवेत् मनसि। अहमेव सर्वं करोमि, मां विना किमपि कार्यं नैव प्रचलति इति ईदृशः भावः मनसि मा भूत् इति भगवान् उपदिशति। तथा च मुक्तसङ्गः अनहंवादी, एवमेव यत्किमपि कार्यं कर्तुं धृत्युत्साहसमन्वितः इत्युक्तं। धृतिर्नाम धैर्यम्, उत्साहो नाम उद्यमः। उद्यमः एवं धैर्यम्, इदं कार्यम् अवश्यं कुर्याम् इति एतादृशं धैर्यं मनसि अपेक्षितम्। एवं तदर्थं विशेषतः प्रयत्नोऽपि अपेक्षितः। इदं द्वयं यदि भवति, उद्यमः एवं धैर्यम्, एतद्द्वयं यदि भवति, कस्यचित् कर्मणः कर्तुः पुरुषस्य यदि इदं द्वयं भवति, तर्हि आरब्धं कर्म
बहुधा कृतमेव भवति एताभ्याम्। अनन्तरं तस्य समाप्तिस्तु अनन्तरं क्रियते, परन्तु बहुधा आरब्धं कार्यं धृत्युत्साहाभ्यां बहुधा कृतमेव भवति। यदि आरम्भे एव इमौ द्वौ धृत्युत्साहौ यदि भवतः, तर्हि तत्र निश्चयः कार्यं सम्पद्यत एव इति तत्र निश्चयः अस्माभिः कर्तुं शक्यते। अतः इदं द्वयम् अत्यन्तम् आवश्यकं भवति। अतः धृत्युत्साहसमन्वितः। एवं सिद्ध्यसिद्ध्योर्निर्विकारः, कार्यं सफलं जातं वा निष्फलं जातं वा निर्विकारः भवेत्। सिद्ध्यसिद्ध्योर्निर्विकारः, कार्यस्य सिद्धौ वा असिद्धौ वा निर्विकारो भवेत्। कार्यं सिद्धं चेत्, सिद्धं भगवतः कृपया ज्येष्ठानां मार्गदर्शनेन इदं कार्यं कृतं, तत् कार्यं सिद्धम् इत्येव विभावनीयं। मया एतत् सर्वं कृतम्, इतः परं यद्यत् अहं करोमि तत् सर्वमपि सार्थकं भविष्यति, सफलं भवत्येव, साफल्यम् इति मम सम्पत् इति केनापि न मन्तव्यं। यतोहि साफल्यम् इति यद्वस्तु अस्ति लोके तत् कस्यापि न सम्पद्भूतं न कस्यापि, तत् कस्यापि अधीनं न भवति। साफल्यं प्रयत्नस्यैव अधीनं भवति। तत् कस्यापि पुरुषस्य साफल्यम् इति यद्वस्तु अस्ति तत् कस्यापि न अधीनमस्ति। तर्हि कस्य अधीनं भवति साफल्यम् इत्युक्ते प्रयत्नस्य अधीनं भवति। प्रयत्नाधीनमेव भवति साफल्यं, न तु पुरुषाधीनम्। अतः यदि कश्चित् पुरुषः कदाचित् सफलो जातश्चेत् तर्हि इतः पदं सर्वदापि सः सफलो भवत्येव इत्युक्ते सति प्रयत्ने सफलो भवति। यदि कदाचित् सः सफलो जातश्चेत् तर्हि इतः परं सर्वदापि सः सफलो भवत्येव इति नैव विभावयितुं शक्यते। प्रयत्नः कृतश्चेत् सर्वदा सफलः भवितुमर्हति। अतः साफल्यं कस्यापि अधीनं न भवति, विजयः कस्यापि न अधीनः, किन्तु प्रयत्नस्य अधीनः भवति। दैवस्य प्रयत्नस्य च दैवपुरुषकारयोः अधीनः भवति विजयः। अतः इदम् अवश्यं ज्ञातव्यम्। अतः तत्र कार्यं सम्पन्नं चेत्, सफलं जातं चेत् तर्हि दैवात् मम प्रयत्नेन ज्येष्ठानां मार्गदर्शनेन च इदं कार्यं सम्पन्नम् इत्येव विभावनीयं, न तु मयैव एतत् सर्वं कृतम् इत्येवम्। अतः एवं यदि कार्यं न सम्पन्नं, यदि कार्यं सफलं न जातं तर्हि तदानीं बहवः लोके किं कुर्वन्ति, यदि तैः सङ्कल्पितं कार्यं नैव सफलं जातं चेत् तदानीं बहवः किं कुर्वन्ति, तर्हि मया किमपि कर्तुं न शक्यते, अहम् अत्यन्तम् अकुशलः, इतः परं मया किमपि कर्तुं न शक्यते इत्येवं ते मन्यन्ते। बहुधा दुःखिताः भवन्ति ते। तदनन्तरं पुनः कार्यान्तरं कर्तुं नैव प्रयतन्ते, परन्तु तथा न कर्तव्यम्। अधुना कार्यं सफलं न जातं चेत् तर्हि किं चिन्तनीयं, किं मन्तव्यम् अस्माभिः, कुत्रापि प्रयत्नः न्यूनो जातः, तर्हि इतः परं पुनः अधिकप्रयत्नेन प्रयत्नातिशयं कृत्वा इदं कार्यं मया सम्पादनीयम्। कृते प्रयत्ने कुतः कार्यं नैव सिद्ध्यति। अतः अवश्यं सिद्ध्यति, परन्तु मदीयः प्रयत्नः न्यूनो जातः, तर्हि पुनरेकवारं सम्यक्तया प्रयत्नं कृत्वा इदं कार्यं सम्पादनीयम् इति तत्र प्रवृत्तः भवेत्। न तु सर्वथापि दुःखितः, तर्हि इतः परम् इदं कार्यं मया कर्तुं न शक्यते इति चिन्तनीयं, तथा नैव चिन्तनीयम्। अतः इदमेव भगवान् तत्र विवक्षति, सिद्ध्यसिद्ध्योर्निर्विकारः। एतादृशरीत्या यः कार्याणि करोति, तत्र फलसङ्गरहितः, अहङ्काररहितः, एवं रीत्या तत्र धृत्युत्साहसमन्वितः, सिद्ध्यसिद्ध्योर्निर्विकारः यः कार्याणि करोति सः सात्विकः कर्ता इत्युच्यते इति भगवता उक्तं। तत्र एतादृशः उपदेशः ये अत्र इदानीं पुरतः सन्ति, अथवा ये अत्र ग्रामे सन्ति, ये अत्र अस्मिन् राज्ये सन्ति, ये अस्मिन् देशे सन्ति, एतादृशानामेव अयम् उपदेशः अपेक्षितः इति नास्ति। यः कोऽपि जनः भवतु अस्मिन् प्रपञ्चे, सः एतद्धर्मावलम्बी वा भवतु, अन्यो वा भवतु, नास्तिको वा भवतु, यः कोऽपि भवतु, तदर्थम् अयम् उपदेशः अत्यन्तम् आवश्यकः एव। एतादृश उपदेशः अवश्यं भवेदेव। यतोहि तत्र वेदे उच्यते, ब्रह्म प्रजापतिः यदा सृष्टिं
विधातुम् आरब्धवान् तदानीं प्रथमे एव प्रयत्ने सृष्टिः नैव सम्पन्ना, अपेक्षितसृष्टिः नैव सम्पन्ना। तत्र यदा श्रुतौ अस्ति प्रजापतिर्कामयेत प्रजासृजेयेति स तपोतप्यता स सर्पान् सृजता। प्रथमसृष्टौ सर्पाः सृष्टाः, तेन तस्य सन्तोषो न जातः। मया एतेषां सृष्टिः न चिकीर्षिता, मया मनुष्याणां सृष्टिः चिकीर्षिता। ये धर्मानुष्ठाने समर्थाः भवन्ति तादृशानां सृष्टिः मया चिकीर्षिता अस्ति। अतः न एते मम शुश्रूषाविषयाः इति सः ज्ञात्वा पुनः सोकामयत, तत्र सद्वितीयम् अतप्यत इति द्वितीयवारं पुनः सः तपः अनुष्ठितवान्। तदानीं के उत्पन्नाः? स वयागुस्य सृजत, वयांसि पक्षिणः उत्पन्नाः इति तद् द्वितीयसृष्टौ ते उत्पन्नाः। परन्तु तेषामपि धर्माद्यनुष्ठाने तत्र धर्माद्यनुष्ठाने असामर्थ्यम् अनुसन्धाय पुनः असन्तुष्टः सः पुनः सतृतीयमतप्यत। तदानीं तृतीयप्रयत्ने मनुष्याः सृष्टाः आसन्। अतः त्रिः प्रयत्नं कृत्वा अपेक्षितां सृष्टिं सः अकरोत् प्रजापतिः इति तत्र वेदे उच्यते। अतः बहुधा प्रयत्नः अस्माभिः कर्तव्यः। भगवता तदेव उच्यते, सिद्ध्यसिद्ध्योर्निर्विकारः। यदि सिद्धिर्जाता तर्हि निर्विकारेण भाव्यं, यदि सिद्धिर्न जाता तर्हि इतः परम् इतोपि मया किमपि कर्तव्यमासीत् इति मत्वा पुनः तत्र प्रवर्तितो भवेत् इत्येवं। यदा प्रजापतेरेव तादृशी स्थितिर्वर्तते तर्हि अन्येषां मनुष्याणां प्रजापतेः यदा तादृशी स्थितिः तर्हि प्रजानां स्थितिः कीदृशी भवेत्, प्रजाभिः कियान् प्रयत्नः कर्तव्यः इति पार्थक्येन नैव वक्तव्यमस्ति। अतः तदेव भगवान् अत्र वदति, सिद्ध्यसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते इति। तर्हि अनन्तरं तामसः तत्र राजसस्य कर्तुः गुणाः अत्र भगवता उक्ताः सन्ति। कीदृशो न भवेत् इति अत्र उच्यते। रागी कर्मफलप्रेप्सुः, लुब्धः हिंसात्मकः अशुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः इति भगवता उक्तं। रागी तत्र कर्मणि रागेण सह प्रवर्तते। वस्तुतः कथं प्रवर्तितव्यं? शास्त्रेण इदमुक्तम्। अतः अस्माभिः तत्र शास्त्रेण इदमुक्तं चेत् तत्र अस्माभिः प्रवर्तनीयमेव। एतत् कर्तव्यमिति नियमः अस्ति। नियमः इति कः उच्यते? यदवश्यं कर्तव्यं भवति, तत्र इच्छा अस्ति, कर्तुः इच्छा अस्ति वा न वा इति नापेक्षितं। नियमः इत्युक्ते कर्तव्यमेव। यदि इच्छानुसारं क्रियेत तदानीं किं स्यात्? कश्चित् कुर्यात्, कश्चित् न कुर्यात्, कश्चित् अन्यथा कुर्यात्, कश्चित् न्यूनं कुर्यात्, कश्चित् अधिकं कुर्यात्, इच्छायाः अननुगतत्वात्। अतः किं भवति? नियमः क्रियते, एतदेव कर्तव्यम्, एतावदेव कर्तव्यं, तदानीमेव कर्तव्यम्, एवमेव कर्तव्यम् इत्येवं यदि नियमः क्रियते तर्हि कर्तुः इच्छा अस्ति वा न वा इति तन्नापेक्षितं। तत्र सः इच्छतु वा मा वा एवं कर्तव्यमेव, अयं नियमः, स एव नियमः इत्युच्यते। अतः तत्र नियमः इति अत एव क्रियते। अन्यथा सर्वेपि स्व इच्छानुसारं प्रवर्तेरन् यथा कथञ्चित् कुर्युः इति मत्वैव शास्त्रेषु नियमाः क्रियन्ते। एवं कर्तव्यमिति नियमः। अतः नियमेन तत्र प्रवर्तितव्यम्। अयं तु रागी किं करोति? रागेण प्रवर्तते। तदानीं किं भवति? कदाचित् प्रवर्तेत, कदाचित् न प्रवर्तेत, कदाचित् सम्पूर्णं कुर्यात्, कदाचित् न्यूनं कुर्यात्। एवं रीत्या तत्र यथेच्छं तत्र प्रवृत्तिः स्यात्। तेन सिद्धिः समीचीनतया नैव प्राप्तुं शक्यते अस्माभिः। राजसस्य कर्तुः ईदृशी प्रवृत्तिर्भवति। रागी सः रागेण प्रवर्तते कर्मणि तस्य रागः अस्ति। एवमेव कर्मफलप्रेप्सुः, फलेपि तस्य रागः भवति। फलप्राधान्येनैव सः कर्मणि प्रवर्तते। इत्युक्ते फले सर्वदा फलस्यैव चिन्ता भवति। केचन विद्यार्थिनः भवन्ति, तेषां सर्वदा अङ्केष्वेव चिन्ता भवति। कीदृशाः अङ्काः मया अवाप्यन्ते, तत्र कीदृशी श्रेणिः मया अवाप्यते, मया पदकम् अवाप्य सुवर्णपदकम् अवाप्यते वा न वा इत्येव चिन्तयन्ति। तस्य चिन्ता नैव कर्तव्या, अध्ययनस्य चिन्ता कर्तव्या। अध्ययनं सम्यक् कर्तव्यं, तदानीं सर्वेपि अङ्काः श्रेणयः सर्वेपि स्वयमेव प्राप्नुवन्ति अस्मान्। परन्तु बहवः विद्यार्थिनः एवं कुर्वन्ति, बहवः अङ्काः मया प्राप्तव्याः, अङ्कानां विषये एव तेषां श्रद्धा भवति, अध्ययनस्य विषये तेषां श्रद्धा न भवति।
अङ्कानां विषये एव श्रद्धाधानाः अध्ययनं नैव कुर्वन्ति, तदानीं किं भवति, अङ्काः नैव प्राप्तुं शक्यन्ते। तदानीं पुनः चिन्ताक्रान्ताः भवन्ति। यथा पूर्वं सिद्ध्यसिद्ध्योर्निर्विकारः इत्यत्र सविकाराः भवन्ति। ते असिद्धिः भवति, प्रयत्नः न कृतः इति कृत्वा असिद्धिर्भवति, असिद्धौ सविकाराः भवन्ति। एवं रीत्या भवति लोके स्थितिः, परन्तु तथा न कर्तव्यम् इति भगवता उच्यते। इत्युक्ते तादृशः कर्ता राजसः भवति इत्युच्यते भगवता। कर्मफलप्रेप्सुः इत्युक्ते फलार्थं कार्यं कर्तव्यमिति तु अस्ति एव, तर्हि निष्फलं कार्यं कर्तव्यम् इति नार्थः। कर्मफलप्रेप्सा मा भूद्वा, कर्मफलप्रेप्सा नास्ति चेत् फलस्य चिन्ता एव न क्रियते चेत् तर्हि निष्फलं कार्यं कर्तव्यमिति नार्थः। न कुर्यान् निष्फलं कर्म इति शास्त्रेण एव उच्यते। तर्हि किं कर्तव्यं, फलार्थमेव कार्यं करणीयं, तथापि फलस्य चिन्ता न कर्तव्या, कार्यस्यैव चिन्ता कर्तव्या इति भगवतः आशयः। कर्मफलप्रेप्सुः सः राजसः कर्ता भवति। एवं लुब्धः इत्युक्ते परद्रव्येषु सञ्जाततृष्णः इति तत्र भगवत्पादैः भाष्यविवरणं क्रियते। परद्रव्येषु सञ्जाततृष्णः तीर्थादिषु, यदा तीर्थक्षेत्राणि गच्छति, यत्र वित्तस्य व्ययः अवश्यं कर्तव्यः, यादृशे प्रदेशे वित्तस्य व्ययः क्रियते चेत् अस्माभिः समीचीनं फलम् अवाप्यते, तादृशस्थले अयं लुब्धः प्रवर्तते, लुब्धो भवति। तत्र तीर्थादिषु तः द्रव्यस्य व्ययमेव न करोति, तादृशः अत्र लुब्धः इति भगवत्पादैरुच्यते। परद्रव्येषु सञ्जाततृष्णः तीर्थादिषु द्रव्यव्ययम् अकुर्वाणः, यत्र अवश्यं कर्तव्यमस्ति, यत्र कृतः व्ययः अक्षय्यं फलं प्रापयति अस्मान्, तादृशस्थले व्ययमेव न करोति सः इति, सः लुब्धः इति तत्र भगवत्पादैरुक्तम्। अनन्तरं हिंसात्मकः इति। हिंसात्मकः इत्युक्ते कः, स्वकार्यं कर्तुम् अन्यान् हिनस्ति सः, तत्र परवृत्तिच्छेदनपरः इति भगवत्पादैः तत्र विवरणं कृतं। परवृत्तिच्छेदनं कृत्वा स्वकार्यं सः करोति, एवं रीत्या सः करोति, अतः सः हिंसात्मकः। एवम् अशुचिः इत्युक्ते बाह्यशौचरहितः, सः बाह्यशौचरहितः अन्तरशौचरहितश्च इत्युक्ते बाह्यशौचरहितः इत्येव अत्र विशेषतः विवक्षितः अस्ति अर्थः। तत्र बाह्यशौचरहितः इत्युक्ते यत्किमपि कार्यम् अस्माभिः क्रियते तत् सम्यक्तया कर्तव्यं भवति। लोके केचन भवन्ति, तैः किमपि कार्यं कृत्वा गतं चेत् तेन एकेन किमपि कार्यं कृत्वा गमनानन्तरं 10 जनैः तत्सर्वमपि समीकर्तव्यं भवति। तेन तु एकेन कार्यं कृत्वा गतं, परन्तु सः किं करोति, कार्यं तेन किञ्चिदेव कृतं, तेन तत्र बहुधा तेन तत्र तानि वस्तूनि यत्र कुत्रापि स्थापितानि भवन्ति, परन्तरं तानि सर्वाण्यपि तेषां सर्वेषामपि उपसंहारः कर्तव्यः चेत् अन्यैः महान् प्रयत्नः कर्तव्यः भवति। एतादृशरीत्या कार्याणि कुर्वन्ति केचन। अतः हिंसा। अशुचिः हर्षशोकान्वितः, पूर्वं सिद्ध्यसिद्ध्योर्निर्विकारः इत्युक्तं, तद्व्यतिरेकः अत्र उच्यते। हर्षशोकान्वितः, कार्यं जातं चेत् तर्हि महान् हर्षस्य पराकाष्ठा तेन गम्यते। यदि कार्यं न सम्पन्नं तर्हि अत्यन्तं दुःखितः भवति, तर्हि इतः परं नैव करोमि, मया किमपि कर्तुं न शक्यते, मदीयं जीवनमेव व्यर्थम् इत्येवं रीत्या मन्यन्ते। तत्र हर्षशोकान्वितः कर्ता, सः राजसः परिकीर्तितः यदि भगवता उक्तम्। अनन्तरम् इतः परं तामसः अस्ति। तामसस्य विषये भगवता उक्तम्, अयुक्तः प्राकृतः स्तब्धः शठः नैष्कृतिकः अलसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते इति। अयुक्तः इत्युक्ते असमाहितः इत्यर्थः, असमाहितचित्तः। अत्र इदानीं कार्यं कुर्वन्नस्ति, मनसि तु अन्यत् किमपि चिन्तयति, यत्र मनस्तु अत्र नास्ति, मनसा यत्किमपि चिन्तयति, यत् क्रियते तत्रैव अवधानं नास्ति तस्य, यत्किमपि करोति मनस्तु अन्यत्र सञ्चरति तस्य, सः असमाहितः। अयुक्तः। प्राकृतः इत्युक्ते अन्यैः सह तत्र ग्राम्यया शैल्या व्यवहरति। प्राकृतः इत्युक्ते सम्यक् न व्यवहरति अन्यैः सह। अन्यैः कथं वर्तितव्यम् अस्माभिः, तत्र मृदुस्वभावैः अस्माभिः अन्यैः सह व्यवहारः कर्तव्यः। परन्तु केचन भवन्ति लोके, सः अन्यान्
अत्यन्तं तुच्छत्वेन पश्यति, एते अत्यन्तं तुच्छाः इति पश्यति, अन्यैः सह सर्वदापि तत्र अपशब्दान् प्रयुङ्क्ते, ये शब्दाः न प्रयोक्तव्याः तादृशान् शब्दान् प्रयुङ्क्ते, एतादृशरीत्या भवति कश्चित्, अन्येषाम् अवज्ञां करोति, एवं रीत्या व्यवहारं कुर्वन्ति एते तामसाः जनाः। अयुक्तः प्राकृतः स्तब्धः इत्युक्तं। स्तब्धः इत्यनेन किमुच्यते, तत्र भगवत्पादैः तत्र विवरणं दत्तं। स्तब्धः इत्युक्ते दण्डवत् न नमति कस्मैचित् इति भगवत्पादैरुक्तं। दण्डवत् कस्मैचिदपि न नमति इति, यतोहि यदि अस्माभिः किमपि कार्यं कर्तव्यं तत्र ये ज्येष्ठाः मार्गदर्शकाः भवन्ति तेषां निकटे गत्वा तेषां प्रणामः कर्तव्यः, प्रणामोपि यदि कर्तव्यः तर्हि अवश्यं कर्तव्यः। तादृशाः ज्येष्ठाः यदि ते भवन्ति तेषां निकटे गत्वा दण्डवत् एवं रीत्या तिष्ठति चेत् तदानीं तेषां ये मार्गदर्शकाः भवन्ति तेषाम् एतदुपरि अविश्वासः भवति, श्रद्धा नैव भवति एतदुपरि। अस्मै उपदेशः कर्तव्यः इति इच्छैव तेषां नैव उत्पद्यते। यदि विनीतः भवति तर्हि अयं विनीतोऽस्ति, विनीताय अस्माभिः उपदेशः कर्तव्यः इति ते उपदेशार्थं प्रवर्तन्ते। एते तु किं कुर्वन्ति, मया कुत्रापि प्रणामः न क्रियते, मया तु एवमेव दण्डवत् स्थीयते, अहं तु दण्डवत् तिष्ठामि, सर्वेपि आगत्य मम कार्यं कुर्युः इति यदि मन्यते तदानीं कार्यं नैव भवति। दण्डवत् न नमति कस्मैचित् अयं तामसः कर्ता इति। तर्हि अयुक्तः प्राकृतः स्तब्धः षठः। षठः इत्यस्य भगवत्पादैः अर्थः उक्तः शक्तिगूहनकारी इति। शक्तिगूहनकारी इत्युक्ते अस्य कस्यचित् कार्यस्य करणे शक्तिरस्ति, वस्तुतः शक्तिरस्ति, परन्तु सः स्वशक्तेः आच्छादनं करोति। यदि इदं कार्यं कुरु इति अस्माभिरुच्यते तदा सः किं करोति, मम अद्य उदरवेदना अस्ति, इदं कार्यं कर्तुं न शक्यते, तर्हि परश्वः श्वः इदं कार्यं भवतु इति पुनः यदि तस्य उच्यते तदानीं मम इदानीं शिरोवेदना अस्ति, तर्हि अनन्तरं पुनः दिनान्तरे इदं कार्यं कुरु इत्युक्ते अद्य अहम् उत्थातुमेव न शक्नोमि, किमपि कार्यं कर्तुं न शक्यते। सदा स्वशक्तिगूहनकारी भवति, वस्तुतः तस्य शक्तिरस्ति परन्तु सः कार्यं न करोति, मम एतत् सर्वं मया कर्तुं न शक्यते, तादृशी शक्तिर्नास्ति इत्येव वदति सर्वदापि। शक्तिगूहनकारी इति तत्र अर्थः उक्तः। अतः षठः नैष्कृतिकः। एवम् अत्र नैष्कृतिकः इत्युक्ते अत्रापि अन्येषां हिंसादिकं कृत्वा सः कार्यादिषु प्रवर्तते। अलसः इत्युक्ते जानन्त्येव सर्वेपि, अलसः आलस्यं तु जानन्त्येव। एवं विषादी इत्युक्ते तत्र पूर्वोक्तरीत्या यदि कार्यं न जातं तर्हि सर्वदा सः विषादी इत्युक्ते यदि कार्यं न जातम् इत्येव न, सर्वदा सः विषण्ण एव भवति। विषण्ण एव इत्युक्ते यः कोऽपि तस्मै कार्यं वक्तुम् आगच्छति, किमपि कार्यं सूचयितुम् आगच्छति, तदानीं सः विषण्णवदनः भवति। तदानीं यः कार्यं वक्तुम् आगतः, सूचयितुम् आगतः, स एव स्वयं निवृत्तः भवति, अयं तु सर्वदा विषण्णः अस्ति, अतः अयं कार्यं नैव करोति इति मत्वा स एव स्वयं निवृत्तः भवति। सर्वदा विषण्ण इव भवति सर्वदा। एवं दीर्घसूत्री च इति उक्तं। दीर्घसूत्री च इत्यत्र विवरणं भगवत्पादैः किमुक्तं, यदद्य श्वो वा कर्तव्यं तन्मासेनापि न करोति इति भागवत्पादैः तत्र भाष्यविवरणं कृतं। यदद्य श्वो वा कर्तव्यं तन्मासेनापि न करोति स एव दीर्घसूत्री इत्युच्यते। विषादी दीर्घसूत्री च कर्ता तामस उच्यते इत्येवं रीत्या तत्र सात्विकस्य राजसस्य तामसस्य च कर्तुः विवरणं भगवता तत्र उक्तमस्ति। एतत् सर्वं मया किमर्थम् उच्यते विस्तरेण अस्मिन् समये इत्युक्ते, एते उपदेशाः ये सन्ति गीतायाम्, एते उपदेशाः ये सन्ति, एते सर्वेपि न केवलम् अत्रत्यानां केषाञ्चिदेव प्रयोजनाय, किन्तु अस्मिन् जगतीतले विद्यमानानां सर्वेषामपि जनानाम् उपयोगाय एते उपदेशाः भवन्ति। अतः एतादृशाः विचाराः अस्यां भाषायाम् उपनिबद्धासु उपदिष्टाः सन्ति। अतः एतेषां ज्ञानं यदि अस्माकं भवति तर्हि एतदनुसारं किं कर्तव्यं किं न कर्तव्यम् इति द्वयमपि ज्ञात्वा
किं यत् कर्तव्यतया उपदिष्टं तदस्माभिः क्रियते चेत् यत् न कर्तव्यमित्युक्तं तदस्माभिः त्यज्यते चेत् सर्वथापि अस्माभिः श्रेयः प्राप्तुं शक्यते। एतादृशाः विषयाः अस्यां भाषायाम् उपनिबद्धेषु ग्रन्थेषु विस्तरेण उपदिष्टाः सन्ति। अतः कर्ता ईदृशः भवेत् इति एवं रीत्या अनन्तरं पुनः कर्म कीदृशं भवेत्, ज्ञानं बुद्धेर्भेदं धृतेश्चैव इत्यादिकम् अपि अग्रे उपदिष्टमस्ति। अतः विशेषेण यः कोऽपि स्वकार्यं कर्तुं प्रवर्तते लोके, यतोहि उक्तरीत्या पूर्वोक्तरीत्या सर्वेपि किमपि कार्यं कुर्वन्त्येव, यत्किमपि कार्यं सर्वेपि कुर्वन्त्येव, परन्तु तत्काले कर्ता कीदृशो भवेत्, कीदृशाः गुणाः अस्माभिरास्थेयाः, कीदृशाः गुणाः त्यक्तव्याः इत्येवम् अत्र उपदिश्यते। अतः एतादृशान् अत्र प्रतिपादिताः ये सात्विकाः गुणाः ते गुणाः अस्माभिः प्राप्तव्याः, ये राजसाः तामसाश्च उक्ताः ते अस्माभिः त्यक्तव्याः। विशेषतः तत्र उक्तरीत्या तत्र सिद्ध्यसिद्ध्योर्निर्विकारः धृत्युत्साहसमन्वितः एवं रीत्या कार्ये प्रवर्तेत इति भगवतः अयम् उपदेशः अस्ति। यतो यत्किमपि कार्यं कर्तव्यं चेत् एतत् सर्वं तत्र सिद्ध्यसिद्ध्योर्निर्विकारः इत्येवम् एते गुणाः अत्र ये उपदिष्टाः ते अवश्यम् अपेक्षिताः सन्ति। कदापि मया इदं कार्यं कर्तुं न शक्यते इति नैव मन्तव्यं, प्रयत्नः कर्तव्यः। प्रयत्नः कृतश्चेत् अवश्यं कार्यं सिद्ध्यत्येव। एवं तत्र दैवानुकूल्यमपि भवति, ये ज्येष्ठाः सन्ति, ये गुरवः सन्ति, तेषाम् आशीर्वादाः अपि सन्त्येव। तान् अवलम्ब्य प्रयत्नञ्च अवलम्ब्य सर्वदापि अवश्यम् इदं कार्यं भवति इत्येव धृत्युत्साहसमन्विताः कार्यं कुर्युः इति अत्र भगवान् उपदिशति। यतोहि एवम् एतादृशः भावः अपेक्षितः अस्माकम्, इदं कार्यं भवति, यत्किमपि जायमानमस्ति तत्सर्वमपि साधुतयैव अस्माभिः स्वीकर्तव्यं। तेन अस्माकं कश्चन मार्गः लभ्यते। यदि यद्यद् जायते तत्सर्वमपि असाधुतया यदि वयं गृह्णामः, असाधुदृष्ट्यैव यदि पश्यामः, तर्हि किं भवति, विद्यमानोऽपि मार्गः आवृतः भवति। यदि साधुतया सर्वमपि वयं गृह्णीमः तदानीम् अविद्यमानोऽपि मार्गः तत्र सृष्टः भवति। यदि असाधुतया वयं गृह्णीमः, असाधुदृष्ट्या यदि वयं पश्यामः, तर्हि विद्यमानोऽपि मार्गः आच्छादितो भवति। अतः एतादृशी दृष्टिः अपेक्षिता इति। अत एव तत्र एका कथा अस्ति, एकां कथां स्मरामि। कदाचित् कस्मिंश्चित् देशे कश्चित् राजा आसीत्, तस्य निकटे कश्चन अमात्यः आसीत्। तत्र अमात्यः सर्वदापि यत्किमपि भवतु, सः सर्वदापि इदम् अस्माकं श्रेयसे एव इत्येवं वदनशीलः आसीत्। यत्किमपि भवतु, इदम् अस्माकं श्रेयसे एव, अस्माकं श्रेयसे एव, इदं साधुत्वेनैव अस्माभिः ग्राह्यम् इत्येव सर्वदा सः वदन्नासीत्, अस्माकं श्रेयसे एव। परन्तु तत्रापि यदा इदम् अस्माकं श्रेयसे एव इति वक्ति अयम् अमात्यः, वस्तुतः श्रेये एव राज्ञा प्राप्तमासीत्। तथा च राज्ञोपि तदीयवचनस्य उपरि विश्वासः आसीत्। यत्किमपि प्रवर्तते चेत् यदि अस्य मुखात्, अमात्यस्य मुखात् इदम् अस्माकं श्रेयसे एव इति वचः निर्गच्छति, तदानीं तदस्माकं श्रेयसे एव भवति, तन्मम श्रेयसे एव भवति इति विश्वासोऽपि तस्य आसीत् राज्ञः अमात्यवचनस्य उपरि। एवमेव गच्छता कालेन कदाचित् राज्ञः अङ्गुलिः छिन्ना आसीत्। तदानीम् एतद् ज्ञात्वा अनुपदमेव सः अत्र आगतः, तत्र अमात्यः राज्ञः निकटम् आगतः। तदानीम् अवोचत्, मम भो राजन् कथमस्ति इति अप्राक्षीत्। अत्यन्तं पीडितोऽहम् इति राजा अवोचत्। अत्यन्तं पीडाम् अनुभवामि इति सः अवोचत्। तदानीमपि अमात्येन इदमेव उक्तम्, इदमपि अस्माकं श्रेयसे एव इति अमात्येन उक्तं। तच्छ्रुत्वा राजा नितरां क्रुद्धो जातः तत्काले।
अन्यत्र तत्र कालान्तरे तु तेन तथैव कथ्यमानमासीत्, तेन राजा सन्तुष्टः आसीत्। इदानीं यदा पीडितः अस्ति, अत्यन्तं पीडितोऽस्ति राजा, इदानीमपि अनेन एवम् उच्यते इति श्रुत्वा सः अत्यन्तं क्रुद्धो जातः। क्रुद्धो भूत्वा राजा अवोचत्, अरे मूर्ख, मम अहं पीडाम् अनुभवन्नस्मि, इदानीम् इदमपि श्रेयसे भवति, मम पीडा श्रेयसे भवति वा, राज्ञः पीडा श्रेयसे भवति वा? राज्ञ एव यदा पीडा अस्ति, राजैव यदा पीडितः अस्ति, तर्हि प्रजानां किं श्रेयः भवति? राज्ञोपि श्रेयो नास्ति, प्रजानामपि श्रेयः नास्ति। अतः श्रेयसे इति उच्यते त्वया, इदं कथम्? अतः तत्र अपष्ठूक्तं त्वया, गच्छ इतः, इतः परं तव मुखावलोकनं नैव कर्तुमिच्छाम्यहम् इति उक्तं। तेन अयं विस्मितो जातः। तथापि भवतु, भवता राज्ञः आज्ञा परिपालनीया एव, भवतु इति सः गृहं गच्छन् राज्ञा सह अवोचति, इदमपि मम श्रेयसे एव, भवद्भिः अहं निष्कासितः कार्यात् स्थानात्, अस्मात् स्थानात् निष्कासितोऽस्मि, इदमपि मम श्रेयसे एव इति प्रणामं कृत्वा गृहं गतः। किञ्चित् दिनानन्तरं क्रमेण अयं व्रणः तत्र शान्तप्रायो जातः। तदानीं राज्ञः मृगेच्छा उत्पन्ना, मृगयां कर्तुं राज्ञः इच्छा उत्पन्ना आसीत्। सः मृगयार्थं प्रस्थितः। यतोहि राज्ञां तु तेषां तु तादृशी इच्छा भवति, मृगयेच्छा भवति तेषां, स्वाभाविकी सा। अतः मृगयां कर्तुं सः गतः। किञ्चित् दूरं बहु तत्र कञ्चन प्राणिनम् अनुधावन् सः बहुदूरं गतः आसीत् राजा। तेन सह 500 सैनिकाः आसन्, तैरपि सः न लब्धः, तेषामपि तदनुगमनं कर्तुं न शक्तमासीत्। अयं तु अत्यन्तं दूरं गतः। तथा गच्छन् गच्छन् बहुदूरं गतः। बहुदूरगमनानन्तरं सः देशान्तरमेव प्राप्तः आसीत्। तत्र वनस्य मध्यं सः प्रविष्टः। तत्र ये व्याधाः भवन्ति, व्याधाः, तत्र केचन व्याधाः, कापालिकाः इत्यादयः आसन्, तेषां देशं प्राप्तः आसीत् सः। तत्र गमनानन्तरं परन्तु सः मृगस्तु नैव लब्धः। यं मृगम् अन्वधावत् सः मृगस्तु नैव लब्धः आसीत्। बहुदूरगमनानन्तरम् अनेन मार्गः विस्मृतः आसीत्। तर्हि इतः परं कुत्र गन्तव्यं? ये 500 जनाः अनुगन्तारः आसन् तेपि नैव सन्ति इदानीम् अनेन सह। इदानीं किं कर्तव्यमिति सः इतस्ततः पर्यटन् आसीत्। तदानीं तत्रत्याः ये व्याधाः सन्ति तैः अयं गृहीतः आसीत्। अयं गृहीतः स्वराजस्य निकटं नीतः आसीत् सः। तत्र गमनानन्तरं तदीयः राजा एतं राजानं दृष्ट्वा अवोचत्, अयं यौवनविशिष्टः युवा अस्ति, अत्यन्तं सुन्दरः अस्ति, तदीयभूषादिकम् अत्यन्तं समीचीनमस्ति। अस्माभिः वनदेवतायै कश्चन प्रत्यर्पणीयः आसीत्। वनदेवतायै वयम् उपासनां कुर्वाणाः स्मः। तस्यै देवतायै एकस्य शिरः कस्यचित् एतादृशस्य कस्यचित् शिरः अस्माभिः निवेदनीयमासीत्। तत्र भागधेयेन अयमेव अस्मान् अन्विष्य मार्गेण आगतः अस्ति। अतः तदर्थं देवतायाः शिरोर्पणार्थम् अस्य शिरच्छेदं कुर्मः इति सः निश्चयं कृतवान्। अनेन बहुधा बोधितः सः अनेन राज्ञा, परन्तु एतदीयां भाषां सः न जानाति, तदीयां भाषाम् अयं न जानाति। बहुधा बोधितः अस्ति। तदानीं सः किमकरोत्? सः व्याधराजः किमकरोत् इत्युक्ते, यस्य शिरश्छेदः क्रियते सः एवमेव किमपि वक्तुं प्रयतते, तस्मात् मोक्षणार्थम् एवमेव किमपि वक्तुं प्रयतते, तेन यत्किमपि उच्यते तत् न श्रोतव्यम् अस्माभिः इत्यपि तेन उक्तं, राज्ञा उक्तं। तेन च अनेन बहुधा बोधितोपि ते नैव एतदुक्तं गृहीतवन्तः, तत्र नावागमंश्च। अनेन यदुक्तं तत् न अवागमन् ते। तदनन्तरं शिरश्छेदं कर्तुं सः देवतायाः गृहन्नीतः आसीत्। अनेनापि निश्चयः कृतः। तर्हि इतः परं मम यममुखदर्शनम् अनिवार्यम् इति अनेनापि निश्चयः कृतः अस्ति। न कोऽपि पन्थाः अवशिष्टोऽस्ति मम इति सः चिन्तितः आसीत्। यदा तस्य शिरसः छेदं कर्तुं प्रवृत्ताः आसन् तत्रत्याः जनाः,
तदानीं तत्र विद्यमानः कश्चन ज्येष्ठः एतद्हस्ते विद्यमानं व्रणम् अपश्यत्। दृष्ट्वा अवोचत् नायं छेदनयोग्यः, अस्य शिरः छेदनार्थं न उपयुज्यते। कुतः? यस्य शिरः अर्पणीयमस्ति सः परिपूर्णशरीरः भवेत्, पूर्णदेहः भवेत्। अस्य तु देहः न पूर्णः अस्ति, अतः अयं छेदनयोग्यो न, तत्र पुरुषान्तरं मार्गयामः इति। तर्हि अयम् आनीतः अस्माभिः तत्र इदानीं किं कर्तव्यम् अस्माभिः इत्युक्ते, यस्मात् देशात् आनीतः तत्रैव गत्वा इमं तत्रैव मुञ्चन्तु मोचयन्तु इति तेन उक्तं। भवतु इति ते सर्वे पुनः तत्रैव गत्वा तम् अमोचयन्। तदनन्तरम् अमात्यस्य वचनम् अनेन स्मृतमासीत् राज्ञा। तस्मिन्नेव दिने अमात्येन उक्तम् इदमपि अस्माकं श्रेयसे एव भवति इति तस्मिन्नपि दिने अमात्येन उक्तं। परन्तु तत्र मया श्रद्धा न कृता आसीत् तदीयवचने। अहं क्रुद्धः तस्य निष्कासनम् अकरवम्, तस्मिन्नेव दिने अनेन उक्तमासीत् इति। अनन्तरं सः तत्सर्वमपि स्मृत्वा अनुपदमेव तत्र इतस्ततः गच्छन्, तत्र महान् कालः अतीतः। ते सर्वेपि ये सैनिकाः आसन् ते सर्वेपि मार्गयन्तः एतद्देशं प्राप्ताः। पुनः तैः सह सः स्वराज्यं प्रति न्यवर्तत। तत्र गमनानन्तरं प्रथमतः यदा सः स्वराज्यं गतः प्रथमतः अवोचत् मन्त्रिणम् आह्वयन्तु, अमात्यम् आह्वयन्तु। सः अमात्यः आगतः। सर्वमपि अमात्येन सह सर्वमपि संलापादिकं कृत्वा तस्मै सर्वमपि उक्तवान् राजा। तस्मिन् दिने त्वया उक्तमासीत् खलु इदं श्रेयसे एव भवति इति, अतः तथैव जातम् अस्माकं, तव वचनं तत्र सत्यमेव जातं, सार्थकं जातम् इत्यवोचत्। परन्तु मया इदानीं तत्काले महान् अपराधः कृतः अस्ति, तव निष्कासनं मया कृतम्, अतः क्षन्तव्यः अहम् इति राज्ञा उक्तं। तदानीम् अमात्येन उक्तं भवान् न कमप्यपराधम् अकरोत्, अतः भवान् नैव क्षन्तव्यः मया इति। कुतः इत्युक्ते तस्मिन्नेव दिने मया उक्तम् इदमपि मम निष्कासनमपि मम श्रेयसे एव इति मया उक्तं खलु। अहं सर्वदापि भवतः सन्निहितः भवामि, भवतः अहं सर्वदा सन्निहितो भवामि। यत्र यत्र भवान् गच्छति तत्र सर्वत्रापि अहमपि गच्छामि। यदि तस्मिन् दिने अहं भवता सह अभविष्यं तर्हि अहमपि त्वया साकं वनम् आगमिष्यम्, अहमपि त्वया साकं तावत्पर्यन्तं यत्र भवान् गतः तावत्पर्यन्तम् अहमपि आगमिष्यम्। अहं तु समीचीनः अस्मि, मम देहस्तु पूर्णः अस्ति, मामपि तत्रत्याः अग्रहीष्यन्, ते व्याधाः भवता सह मामपि अग्रहीष्यन्। भवांस्तु अपरिपूर्ण, भवतां शरीरं तु अपरिपूर्णमस्ति इति कृत्वा भवन्तं ते त्यजन्ति, मान्तु मम शिरस्तु ते देवतायै अर्पयिष्यन्त। परन्तु तथा न जातं, यतो मम देहस्तु पूर्णः अस्ति, भवद्भिर्निष्कासनं कृतम्, अतः भवतां न सन्निहितः अहं तु गृहे आसम्, अतः इदमपि मम श्रेयसे एव जातम् इति तेन उक्तम्। अतः यद्यत् प्रवर्तते तत् श्रेयसे एव भवति इति विचिन्त्य अस्माकं कार्यं यदस्ति तदस्माभिः अवश्यं कर्तव्यम् इति अस्याः कथायाः सारांशः अस्ति। इदमेव अस्याः कथायाः अस्माभिर्ज्ञातव्यमस्ति इति। अतः एतादृशी भावना इत्युक्ते साधुदृष्टिः सर्वत्र भवेत्। एवं भवति चेत् कापि न्यूनता जाता, अपेक्षितं फलं न प्राप्तं, तर्हि विकारः न प्राप्तव्यः। तर्हि इतः परं किमपि कर्तव्यमस्ति, इतोपि किमपि कर्तव्यमासीत् मया, अतः तादृशप्रयत्नातिशयः अधुना मया आस्थेयः इत्येव ज्ञात्वा पुनः ये ज्येष्ठाः सन्ति, अभियुक्ताः सन्ति गुरवः, तेभ्यः मार्गदर्शनादिकं लब्ध्वा विशेषतः कार्ये प्रवर्तितव्यम् इति एतादृशाः उपदेशाः तत्र संस्कृतभाषायां विद्यमानेषु ग्रन्थेषु बहुधा उपलभ्यन्ते। अतः इयं भाषा अत्यन्तम् आवश्यकभाषा, अत्यन्तं प्राचीना च इयं भाषा अस्ति। तत्र अस्याः भाषायाः अनादिकालतः प्रवृत्तिरस्ति। तत्र वेदाः
अनादिकालतः ईश्वरेण निश्वासवत् उक्ताः सन्ति वेदाः। ते सर्वेपि वेदाः संस्कृतभाषायाम् उपनिबद्धाः सन्ति। अतः अस्याः भाषायाः आरम्भकालः कः इति अस्माभिर्नैव वक्तुं शक्यते। अतः अनादिकालतः इयं भाषा अस्माभिः प्राप्ता अस्ति। अतः विशेषतः अस्याः भाषायाः अध्ययनम् अवश्यम् अस्माभिः कर्तव्यं। तत्र अधुनातनकाले तत्र विशेषतः विद्यार्थिनः प्रति इदम् अवश्यं वक्तुम् इच्छामि। अधुनातनकाले बहवः किं कुर्वाणाः सन्ति इति कृत्वा किं कुर्वाणाः सन्ति इति चेत् तत्र मिथ्या संशोधनादिकं किमपि कृत्वा संस्कृतभाषा प्राचीनभाषा न, किन्तु अन्या कापि भाषा प्राचीन, इतोपि अन्याः भाषाः सन्ति ये संस्कृतादपि प्राचीनाः इत्येवं निरूपयितुं प्रयतमानाः सन्ति। तत्र न अन्यत् किमपि कारणं नास्ति, अस्यां भाषायाम् ईर्ष्या तेषाम्। अस्याः भाषायाः यद्वैभवं यन्माहात्म्यमस्ति तत्र ईर्ष्यया एवं रीत्या बहवः कुर्वाणाः सन्ति, मिथ्या संशोधनादिकं कृत्वा नेयं प्राचीना भाषा, अनन्तरम् इयं भाषा जाता, इतः परम् अन्याः भाषा, इतः पूर्वमपि अन्याः भाषाः सन्ति इत्येवं रीत्या वक्तुं प्रयतमानाः सन्ति। वस्तुतः तेषां प्रयत्नः मिथ्याभूत एव। मिथ्याप्रयत्नः कदापि न फलति। तत्कालं फलति चेदपि सर्वदा तु तादृशः प्रयत्नः नैव फलति, परन्तु तादृशे विषये अवहितैर्भाव्यम् अस्माभिः इत्येवम् अहं वक्तुम् इच्छामि। तत्र सत्यं यद्भवति, यत् सत्यं तत् अग्निवत् अस्माभिः आच्छादयितुं नैव शक्यते। यदि अग्निं वयम् आच्छादयितुं प्रयतामहे तत्कालं तस्य आच्छादनादिकं भवितुम् अर्हति तत्कालं, परन्तु अनन्तरं स्वयमेव अग्निः तत्र अस्माकं पुरतः प्रादुर्भवति। यद् आच्छादनं कृतमस्ति, आच्छादयितुं कश्चित् प्रवृत्तः, यद् आच्छादनम् अस्माभिः कृतमस्ति तमपि तत्र भस्मीभावं नीत्वा स्वयमेव अग्निः प्रकटितः भवति। अतः संस्कृतभाषा इदं सत्यमपि तादृशं भवति। सत्यम् इति यदस्ति लोके, सत्यं वद इत्यादि श्रुतिषु सत्यस्य माहात्म्यं, पुराणादिषु सत्यस्य माहात्म्यम् उक्तं। सत्यमेव जयते इत्येव सर्वैः सत्यस्य माहात्म्यं ज्ञातव्यं चेत् किं कर्तव्यं? सत्यमेव जयते इति वाक्यस्य अनुसन्धानं कर्तव्यं। तादृशं वाक्यं सर्वत्रापि दृश्यते, देशे सर्वत्रापि दृश्यते अस्माभिः। तत्र यत्र कुत्रापि गच्छामः तद् सत्यमेव जयते इत्यस्ति। अतः सत्यस्य अस्ति महद्वैशिष्ट्यं। यः सत्यम् अन्यथयितुं प्रवर्तते तदीयः प्रयत्नः तत्कालं फलित इव दृष्टो भवति चेदपि सर्वदा तादृशः प्रयत्नः नैव फलितो भवति। इदानीं तद् आच्छादनं वयं कर्तुं यदि प्रयतामहे तदानीं कालान्तरे सः स्वयमेव प्रकटीकृतः भवति। अतः एवं रीत्या कर्तुं प्रयतन्ते केचन, परन्तु तत्र श्रद्धा न कर्तव्या। इयम् अत्यन्तं प्राचीनभाषा इत्यत्र न कोऽपि सन्देहः अस्ति। अतः सत्यांशः केनापि नैव आच्छादयितुं शक्यते। इदं सर्वैरपि अवश्यं ज्ञातव्यम् इत्यपि अस्मिन् सन्दर्भे वक्तुम् इच्छामि। विशेषतः संस्कृतभाषायाः प्रचारः विशेषतः भवतु, अत्रत्यानां ग्रन्थानाम् अध्ययनं विशेषतः भवतु। तत्रापि अत्र ये अत्यन्तम् उपयुक्ताः विषयाः उपदिष्टाः सन्ति तेषां ज्ञानं जनानां लोकस्य उद्धारार्थं, मनुष्यजन्मनः सार्थक्यार्थं ये उपदेशाः अत्र कृताः सन्ति तेषां ज्ञानं जनानां भवतु। विशेषतः उक्तरीत्या शास्त्रोक्तरीत्या कर्मादिकं कृत्वा सर्वेपि जनाः स्वजीवनस्य सार्थक्यं प्राप्नुवन्तु इति च अस्मिन् सन्दर्भे वयम् आशास्महे। विशेषतः अस्याः भाषायाः प्रचारः भवतु इति अस्मिन् सन्दर्भे वयम् आशास्महे। तत्र आदौ अस्माभिरुक्तरीत्या एतादृश्याः भाषायाः अध्ययनावसरः सर्वैरपि अत्रत्यैः छात्रैः प्राप्तः अस्ति। तदर्थं महती व्यवस्था अत्र राजीवगान्धी परिसरे अस्ति। तां व्यवस्थाम् अनुरुध्य सर्वेपि अत्र अस्याः भाषायाः अध्ययनं कुर्वाणाः सन्ति। अस्ति महती व्यवस्था अत्र। इदानीमेव तत्र भाषणकाले तत्र निदेशकैः उक्तमासीत्, नायं नगरं किन्तु कश्चन ग्रामः
तत्र वनपर्वतादिषु विद्यमानः कश्चन ग्रामः, अत्र महती व्यवस्था अस्ति अध्ययनार्थम्। एतादृशे स्थले एतादृशी व्यवस्था अध्ययनार्थं, संस्कृतभाषायाः अध्ययनार्थम् एतादृशी व्यवस्था अस्ति इत्युक्तौ तत्र भगवत्याः शारदाम्बायाः कृपा, एवम् अस्मद्गुरुचरणानां, सर्वेपि जानन्त्येव, अस्मद्गुरुचरणानां प्रयत्नातिशयः एवं कृपाविशेषस्य, तेषां कृपाविशेषः एवं तेषामेव प्रयत्नातिशयः अत्र निदानं वर्तते। तेषां प्रयत्नातिशयेन इदं विद्यापीठम् अत्र समारब्धं वर्तते। ततः प्रभृति इदं विद्यापीठं विद्वद्भिः, नानाशास्त्रविशारदैः, साहित्यविशारदैश्च विद्वद्भिः विभूषितं सतु बहूनां विद्यार्थिनां संस्कृतभाषायाः शास्त्रप्रचारार्थञ्च, शास्त्राणां च अध्ययनार्थं विशेषतः व्यवस्थां विदधतु इदं विद्यापीठं विराजते इति महतः प्रमोदस्य स्थानं। नानाप्रदेशेभ्यः, नानाराज्येभ्यः विद्यार्थिनः अत्र आगत्य शास्त्राध्ययनं कर्तुम् उत्सुकाः सन्ति, शास्त्राध्ययनं कर्तुम् उत्सहन्ते इत्युक्ते तादृशं वैशिष्ट्यम् अस्य विद्यापीठस्य अस्ति। अत्र च विशेषतः भगवत्याः शारदाम्बायाः, भगवतः चन्द्रमौळीश्वरस्य, अस्मद्गुरुचरणानां च कृपा निदानभूता वर्तते। एवमेव अत्रत्यानां सर्वेषामपि विदुषां, कर्मकराणां सर्वेषामपि अत्र विशिष्टः प्रयत्नोपि अत्र कारणं वर्तते। अतः विशेषतः अस्य अनया व्यवस्थया सर्वेपि अत्र आगताः विद्यार्थिनः अनया व्यवस्थया सम्यक्तया श्रद्धया अध्ययनादिकं कुर्वन्तु। विशेषतः संस्कारमपि प्राप्नुवन्तु। मया बहुवारम् इदमुच्यते, अध्ययनोपि आवश्यकं, संस्कारोपि आवश्यकः। संस्कारसहितम् अध्ययनं विशेषतः फलति। अतः संस्कारमपि प्राप्नुवन्तु, अध्ययनमपि सम्यक्तया कुर्वन्तु, तेन स्वजीवनम् आत्मानं सार्थकयन्तु इति च अस्मिन् सन्दर्भे वयम् आशास्महे। तथा च अत्र निदेशकानाम् एवम् अन्येषामपि अध्यापकानां, विदुषां समेषामपि अस्मिन् सन्दर्भे भूयांसि श्रेयांसि भवन्तु इति वयम् आशास्महे। एवमेव सर्वेषामपि छात्राणामपि भूयांसि श्रेयांसि भवन्तु इति वयम् आशास्महे। एवमेव अत्र ये कर्मकराः सन्ति तेषामपि श्रेयांसि भवन्तु इति वयम् आशास्महे। एवमेव अस्मिन् दिवसे वाक्यार्थभारती इति अयं ग्रन्थः प्रतिवर्षम् अयं ग्रन्थः प्रकाश्यमानः अस्ति। नानाशास्त्रेषु नानावाक्यार्थैः विशिष्टः अयं ग्रन्थः अद्य प्रकाशितो वर्तते। एवमेव भारती इति एतद्वर्षप्रभृति भारती इति नाम्ना, पूर्वं शारदा इत्यासीत्, इदानीं भारती इति नाम्ना अयं वार्षिकग्रन्थोपि अधुना अद्य आविष्कृतः अस्ति। विशेषतः नानालेखैः विभूषितः अयं ग्रन्थोपि अद्य प्रकाशितः अस्ति। विशेषतः सर्वेषां भूयांसि श्रेयांसि भवन्तु। तत्रापि अस्मदीया पाठशाला अत्र वर्तते, सद्विद्यासञ्जीवनी संस्कृतपाठशाला वर्तते। तस्याः पाठशालायाः वार्षिकोत्सवः अत्र प्रचलति। प्रतिवर्षम् अस्मिन्नेव प्रदेशे तस्याः पाठशालायाः वार्षिकोत्सवः प्रचलति। एवमेव राजीवगान्धी संस्कृतपरिसरस्य अयं संस्कृतोत्सवः प्रतिवर्षम् अत्र प्रचलति। प्रतिवर्षं नियमेन अत्र द्वयोरेव वार्षिकोत्सवयोः आचरणम् अस्माकं पुरतः अस्मिन् प्रदेशे, भगवतः सन्निधाने अस्मिन् प्रदेशे उत्सवद्वयम्, एकः उत्सवः संस्कृतपाठशालायाः, सद्विद्यासञ्जीवनी संस्कृतपाठशालायाः, अपरः उत्सवः विद्यापीठस्य। अतः अनयोर्द्वयोरेव संस्थयोः अत्र वार्षिकोत्सवः अस्माकं पुरतः प्रचलति इति इदं विद्यापीठस्य वैशिष्ट्यं, विद्यापीठस्य इदं वैशिष्ट्यं वर्तते इति तत्र अस्मिन् सन्दर्भे वक्तुम् इच्छामः। एवमेव तत्र अन्योपि विशेषः, अत्र तु इदं संस्कृतोत्सवः प्रचलति, तत्र विद्यापीठे तु वार्षिकोत्सवः प्रचलति। वार्षिकोत्सवः तत्र प्रचलति, संस्कृतोत्सवः अत्र प्रचलति। एवं रीत्या प्रतिवर्षनियमेन द्विः एतादृशः सन्दर्भः अस्माभिः द्रष्टुं शक्यते। तत्र स्थलभेदः अस्ति, तथापि सन्दर्भस्तु अयमेव, एतादृश एव सन्दर्भः। अतः द्विः एतादृशः सन्दर्भः अस्माभिः
द्रष्टुं शक्यते इत्येवम् इदं महतः प्रमोदस्य स्थानं। पुनरेकवारं सर्वेषामपि भूयांसि श्रेयांसि भवन्तु। पुनः अस्मिन् वर्षे अद्य प्रभृति एतैरुक्तरीत्या इदानीमेव तत्र अध्ययनादि प्रारम्भः इति पूर्वं बहुवारं तैः उक्तमासीत्। अस्माभिस्तु इदमेव गण्यते, इदमेव परिगण्यते यद् अद्य प्रभृति विद्यापीठस्य प्रारम्भः क्रियते इत्येव अस्माभिः सर्वैरपि विभाव्यते। व्यवहारदृष्ट्या तु तत्र पूर्वं प्रारब्धमासीत्, परन्तु विशेषतः अत्र आगत्य गुरूणाम् अनुग्रहम् अवाप्य अद्य प्रभृति आरभ्यते इति भवतां मनसि विद्यमानः भावः पूर्वमपि बहुवारं प्रकटीकृतः अस्ति, अद्यापि प्रकटीकृतः अस्ति। अतः अस्मिन् सन्दर्भे अपि अस्मिन् वर्षेपि विशेषतः अध्ययनादिकं सर्वमपि समीचीनतया भवतु, सर्वेषामपि श्रेयांसि भवन्तु इति पुनरेकवारम् उक्त्वा अस्मात् भाषणात् विरमामः। हर नमः पार्वतीपतये, हर हर महादेव। अस्माकं परिसरस्य अध्यापकैः आदर्शप्रभृतिभिः शान्तिमन्त्रम् अत्र उच्चार्यते, शान्तिमन्त्रस्य उच्चारणं क्रियते। शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।